ओम हिरण्यपात्रं मदो पूर्णं ददाति नवद्यो स्वामीति एकदैव ब्रह्मणमुपहरति एकदैवेशमानायस्ते ददाति विश्वतश्चक्षुरुत विश्वतोमुखो विश्वतो अष्टवत विश्वतत्वात्तं बाहुभ्यान्नमदिदं परस्त्रे ध्यावा प्रतिवेदनीयं देवे गहावं ध्रुवन्ते रागाभरणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाद्यश्चा राष्ट्रं धारयतां ध्रुवम् ओम शांताकारं मददशेनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिपरिचारगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं ओम श्रियः कान्ताय कल्याणनिधये निधयेऽर्चिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् यज्ञेनायज्ञमयधन्वदेवाः तानि धर्माणि प्रथमाम्यहतन् देहनागं महिमानस्तदन्ते प्रपूर्वे साध्यात् सन्ति देवाः रक्षरक्षां धारयामि कर्पूरमहामङ्गलनिराजनं समर्पयामि प्रत्यक्षदीपं